कौन कहता है आसमां में सुराग नहीं होता, एक पत्थर तो तबीयत से उछालो यारो। आप सभी को नमस्कार। मैं रामनिवास माली आप सबके लिए लेकर आया हूं संस्कृत व्याकरण टेस्ट सीरीज के अंतर्गत सीबीएसई और एनसीईआरटी की पाठ्य पुस्तकों से संग्रहित अति महत्वपूर्ण संस्कृत समास के 101 उदाहरण। यदि आपने भाषा सरिता चैनल को सब्सक्राइब नहीं किया है तो सब्सक्राइब करें, वीडियो को लाइक और शेयर जरूर करें। तो आइए हम शुरू करते हैं संस्कृत व्याकरण टेस्ट सीरीज के अंतर्गत संस्कृत समास के 101 उदाहरण। पहला, मकरालयः इत्यस्य समास विग्रहं कुरुत्। मकराणाम् आलयः षष्ठी तत्पुरुष, मकरालयः इत्युक्ते समुद्रः। प्रश्न क्रमांकः द्वितीयः, तपश्चर्यया इत्यस्य समास विग्रहं कुरुत्। तपसः चर्यया षष्ठी तत्पुरुष समास। प्रश्न क्रमांकः तृतीयः, राजहंसः इत्यस्य समास विग्रहं कुरुत्। राजहंस इसका समास विग्रह कीजिए। राजा च असो हंसः कर्मधारये समासः। चतुर्थः, समलम् इत्यस्य समास विग्रहं कुरुत्। समलम्। मलेन सहितम् अव्ययीभाव समासः। प्रश्न क्रमांकः पंचमः, हरिततरूणाम् इत्यस्य समास विग्रहं कुरुत्। हरिततरूणाम् इसका समास विग्रह कीजिए। हरिताः च ये तरवः तेषां कर्मधारे समासः। षष्ठः प्रश्न, नवमालिका इत्यस्य समास विग्रहं कुरुत्। नवमालिका। नवा मालिका कर्मधारे समासः। प्रश्न क्रमांकः सप्तमः, कज्जलमलिनम् इत्यस्य समास विग्रहं कुरुत्। कज्जलमलिनम्। कज्जलम् इव मलिनम् कर्मधारयः। अष्टमः प्रश्नः, दुर्दान्तदशने इत्यस्य समास विग्रहं कुरुत्। दुर्दान्ते दशने तृतीया तत्पुरुष समासः। नवमः प्रश्नः, उपग्रामम् इत्यस्य समास विग्रहं कुरुत्। उपग्रामम्। ग्रामस्य समीपे अव्ययीभाव समासः। दशाननः इत्यस्य समास विग्रहं कुरुत्। दशाननः। दश आननानि यस्य स बहुव्रीहि समासः। पंचपात्रम् इत्यस्य समास विग्रहं कुरुत्। पंचानां पात्राणां समाहार। पंचपात्रम् द्विगु समासः। द्वादशः प्रश्नः, नयनयुगलम् इत्यस्य समास विग्रहं कुरुत्। नयनयोः युगलम् तत्पुरुष समासः। अयोग्यः इत्यस्य समास विग्रहम्। अयोग्यः। न योग्यः इति न तत्पुरुष समास। निर्बलम् इत्यस्य समास विग्रहं कुरुत्। निर्बलम्, निर्बलः इत्यस्य। बलस्य अभावः अव्ययीभाव समास। निर्बलः, बलस्य अभावः। प्रश्न क्रमांक 15, जलोच्छलन ध्वनि इत्यस्य समास विग्रहं कुरुत्। जलोच्छलन ध्वनि। जलस्य उच्छलन ध्वनि
षष्ठी तत्पुरुष समासः। षोडश स्नानोपकरणम् इत्यस्य समास विग्रहम्। स्नानोपकरणम् स्नानस्य उपकरणम् षष्ठी तत्पुरुषः। महावृक्षः इत्यस्य समास विग्रहं कुरुतु। महान् च असो वृक्षः कर्मधारय समासः। निराहारम् इत्यस्य समास विग्रहं कुरुतु। निराहारम् आहारस्य अभावः अव्ययीभाव समासः। स्थितप्रज्ञः इत्यस्य समास विग्रह। स्थिता प्रज्ञा यस्य स बहुव्रीहि समासः। स्थितप्रज्ञः। 20 प्रश्न वृक्षोपरि इत्यस्य समास विग्रहं कुरु। वृक्षस्य उपरि षष्ठी तत्पुरुष समासः। 21 व्याघ्र चित्रकौ इत्यस्य समास विग्रहं कुरुत्। व्याघ्रः च चित्रकः च द्वन्द्व समासः। 22 धर्मप्रदः इत्यस्य समास विग्रहं कुरुत्। धर्मं प्रददाति इति उपपद तत्पुरुष समासः। विद्याधनम् इत्यस्य समास विग्रहं कुरुत्। विद्याधनम् विद्या एव धनम् कर्मधारय समासः। प्रश्न क्रमांक 24 तत्कृतज्ञता इत्यस्य समास विग्रहं कुरुत्। तत्कृतज्ञता तस्य कृतज्ञता षष्ठी तत्पुरुष समासः। विमूढधीः इत्यस्य समास विग्रहम्। विमूढाधीः यस्य स बहुव्रीहि। 26 अपक्वम् इत्यस्य समास विग्रहं कुरुत्। न पक्वम् नई तत्पुरुष समास। 27 प्रश्न है तत्वार्थ निर्णयः इत्यस्य समास विग्रहं कुरुत्। तत्वार्थ निर्णयः तत्वार्थस्य निर्णयः तत्वार्थ निर्णय षष्ठी तत्पुरुष समासः। 28 वाक्पटुः इत्यस्य समास विग्रहं कुरुत्। वाक्पटुः इसका समास विग्रह कीजिए। वाची पटुः सप्तमी तत्पुरुषः। 29 प्रश्नः आत्मश्रेयः इत्यस्य समास विग्रहं कुरुत्। आत्मनः श्रेयः षष्ठी तत्पुरुष समासः। 30 हतशत्रुः इत्यस्य समास विग्रहं कुरुत्। हतशत्रुः हताः शत्रवः येन सह हतशत्रुः बहुव्रीहि समासः। 31 अहितम् इत्यस्य समास विग्रहं कुरुत्। अहितम् इसका समास विग्रह कीजिए। न हितम् नई तत्पुरुष समास। प्रश्न क्रमांक 32 नीलकंठः इत्यस्य समास विग्रहं कुरुत्। नीलकंठः नीलः कंठः यस्य स बहुव्रीहि समासः। 33 प्रश्न क्रमांकः पितरौ इत्यस्य समास विग्रहं कुरुत्। पितरौ माता च पिता च द्वन्द्व समासः। चतुर्युगम् इत्यस्य समास विग्रहं कुरुत्। चतुर्युगम् चतुर्णां युगानां समाहारः द्विगु समासः।
सिंहभीतः इत्यस्य समास विग्रहं कुरु। सिंहात् भीतः पंचमी तत्पुरुषः। नीलकमलम् इत्यस्य समास विग्रहं कुरु। नीलकमलम्। नीलं च तत्कमलं कर्मधारय समासः। शताब्दी इत्यस्य समास विग्रहं कुरु। शताब्दी। शतानाम् अब्दानां समाहारः द्विगु समासः। शताब्दी। अनुरूपम इत्यस्य समास विग्रहं कुरु। अनुरूपम। रूपस्य योग्यम अव्ययीभाव समासः। अनुरूपम। महादेवः इत्यस्य समास विग्रहं कुरु। महादेवः। महान् च असो देवः कर्मधारयः। पत्र पुष्प फलानि इत्यस्य समास विग्रहं कुरु। पत्र पुष्प फलानि, इसका समास विग्रह कीजिए। पत्रम च पुष्पम च फलम च द्वंद्व समासः। दत्तभोजनः इत्यस्य समास विग्रहं कुरु। दत्तभोजनः। दत्तं भोजनं यस्मै सः बहुव्रीहि समासः। स्नानार्थम इत्यस्य समास विग्रहं कुरु। स्नानाय इदं चतुर्थी तत्पुरुषः। सद्वाचारः इत्यस्य समास विग्रहं कुरु। साधोः आचारः इति षष्ठी तत्पुरुष समासः। बहिर्वनम् इत्यस्य समास विग्रहं कुरु। वनात् बहिः अव्ययीभाव समासः। हरित्रातः इत्यस्य समास विग्रहं कुरु। हरित्रातः। हरिणा त्रातः तृतीया तत्पुरुष समासः। घनश्यामः इत्यस्य समास विग्रहं कुरु। घनश्यामः, इसका समास विग्रह कीजिए। घन इव श्यामः कर्मधारय समासः। धनुष्पाणिः इत्यस्य समास विग्रहं कुरु। धनुष्पाणि। बताइए धनुष्पाणि का समास विग्रह। धनुः पाणौ यस्य सः बहुव्रीहि समासः। अप्रियः इत्यस्य समास विग्रहं कुरु। न प्रियः नई तत्पुरुष समास। अप्रिय न प्रियः। मालाकारः इत्यस्य समास विग्रहं कुरु। मालां करोति इति मालाकारः उपपद तत्पुरुष समासः। उरगः इत्यस्य समास विग्रहम्। उरगः। उरसा गच्छति इति उपपद तत्पुरुष समासः। उरगः। वीणापाणिः इत्यस्य समास विग्रहं कुरु। वीणापाणौ यस्य स बहुव्रीहि समासः। कार्यदक्षः इत्यस्य समास विग्रहं कुरु। कार्यदक्षः। कार्ये दक्षः सप्तमी तत्पुरुष समासः। पंचपात्रम् इत्यस्य समास विग्रहं कुरु। पंचानां पात्राणां समाहार पंचपात्रः। पंचपात्रम् द्विगु समासः। अनास्था
इत्यस्य समास विग्रहं कुरु। अनास्था, न आस्था इति अनास्था, नए तत्पुरुष समास। नख भिन्नः इत्यस्य समास विग्रहं कुरु। नख भिन्नः, इसका समास विग्रह कीजिए। नखे भिन्नः तृतीया तत्पुरुष समासः। यौवनम इत्यस्य समास विग्रहम्। यौवनस्य अत्ययः अव्ययीभाव समासः। पतितपर्णः इत्यस्य समास विग्रहं कुरु। पतितपर्णः, पतितं पर्णं यस्मात् स बहुव्रीहि समासः। इति हरि शब्दस्य समास विग्रहं कुरु। इति हरि, हरि शब्दस्य प्रकाशः अव्ययीभाव समासः। इति हरि। भ्रातृसमः इत्यस्य समास विग्रहं कुरु। भ्रात्रा समः तृतीया तत्पुरुषः। आसिन्धुः इत्यस्य समास विग्रहं कुरु। आसिन्धोः समुद्र पर्यंत अव्ययीभाव समासः। वयो बल शरीराणि इत्यस्य समास विग्रहं कुरु। वयः च बलं च शरीरं च द्वन्द्व समासः। युष्मत् दर्शनात् इत्यस्य समास विग्रहं कुरु। युष्मत् दर्शनात्। युष्माकं दर्शनात् षष्ठी तत्पुरुष। षष्ठी विभक्ति का लोप होगा तो मूल शब्द युष्मत् बचेगा, तो युष्मत् दर्शनात् हो जाएगा। हिमकरः इत्यस्य समास विग्रहं कुरु। हिमकरः, हिमं करोति इति उपपद तत्पुरुष समासः। प्रतिवचनम इत्यस्य समास विग्रहं कुरु। वचनम वचनम प्रति अव्ययीभाव समासः। शरीर सन्निवेशः इत्यस्य समास विग्रहं कुरु। शरीरेण सन्निवेशः तृतीया तत्पुरुषः। सरस्वत्यवतारः इत्यस्य समास विग्रहं कुरु। सरस्वत्याः अवतारः षष्ठी तत्पुरुष। सरस्वत्याः षष्ठी का लोप होगा, मूल शब्द सरस्वती बचेगा और यण संधि के नियम से शब्द बन जाएगा सरस्वत्यावतारः। पीतक्षीरः इत्यस्य समास विग्रहं कुरु। पीतं क्षीरं येन सह बालः बहुव्रीहि समासः। पाणिपादम् इत्यस्य समास विग्रहं कुरु। पाणि च पादौ च एतेषां समाहार द्वन्द्व समासः। यथाशक्तिः इत्यस्य समास विग्रहं कुरु। यथाशक्तिः। शक्तिम अनतिक्रम्य अव्ययीभाव समासः। रामौ इत्यस्य समास विग्रहं कुरु। रामौ। रामः च एक शेष द्वंद्व समासः। बहुफलः इत्यस्य समास विग्रहं कुरु। बहुफलः, इसका बताइए।
बहूनि फलानि यस्मिन् स वृक्षः बहुव्रीहि समासः। बहूनि फलानि यस्मिन् स बहुफलः। कुंभकारः इत्यस्य समास विग्रहं करोतु। कुंभं करोति इति उपपद तत्पुरुष समासः कुंभकारः। कुपुरुषः इत्यस्य समास विग्रहं करोतु। कुत्सितः पुरुषः कर्मधारय समासः। द्वादश इत्यस्य समास विग्रहं करोतु। द्वादश। द्वौ च दश च द्वंद्व समासः। पंचगुः इत्यस्य समास विग्रहं करोतु। पंचगावः यस्य स बहुव्रीहि समासः पंचगुः। भूतपूर्वः इत्यस्य समास विग्रहं करोतु। भूतपूर्वः। पूर्वं भूतः केवल समासः। वृक्षपतितः इत्यस्य समास विग्रहं वृक्षात् पतितः पंचमी तत्पुरुष समासः। अनुरथम इत्यस्य समास विग्रहं करोतु। अनुरथम। रथस्य पश्चात् अव्ययीभाव समासः अनुरथम। अनुकृष्णम कृष्णस्य पश्चात् अष्टाध्यायी इत्यस्य समास विग्रहं करोतु। अष्टानाम् अध्यायानां समाहारः इति द्विगु समास। अष्टानाम् अध्यायानां समाहारः। अनुदारः इत्यस्य समास विग्रहं करोतु। अनुदारः। न उदारः इति अनुदारः न तत्पुरुष समास। न सत्यम असत्यम न न्यायः अन्यायः न धर्मः अधर्मः। इस प्रकार से न उपस्थितः अनुपस्थितः। वाचस्पतिः इत्यस्य समास विग्रहं करोतु। वाचस्पतिः। वाचः पतिः अलुप् तत्पुरुष समासः। चक्रपाणि इत्यस्य समास विग्रहं करोतु। चक्रपाणि। चक्रम पाणो यस्य स चक्रपाणिः बहुव्रीहि समासः। प्राचार्यः इत्यस्य समास विग्रहं करोतु। प्राचार्यः। प्रगतः आचार्यः प्रादि तत्पुरुष समासः। जलमग्नः इत्यस्य समास विग्रहं करोतु। जलमग्नः। जले मग्नः तत् सप्तमी तत्पुरुष समासः। उपग्रामम् इत्यस्य समास विग्रहम्। ग्रामस्य समीपम् अव्ययीभाव समासः। विद्याहीनः इत्यस्य समास विग्रहं करोतु। विद्याहीनः। विद्यया हीनः तृतीया तत्पुरुष समासः। गोहितम् इत्यस्य समास विग्रहं करोतु। गोहितम्। गवेहितम् चतुर्थी तत्पुरुष समासः। हिमालयः इत्यस्य समास विग्रहं करोतु। हिमालयः। हिमस्य आलयः इति
षष्ठी तत्पुरुष समास है। एवमेव देवालयः, देवानाम् आलयः इति देवालयः। पंचवटी इत्यस्य समास विग्रहं कुरु। पंचवटी पंचानां वटानां समाहारः, पंचवटी द्विगु समासः। पुत्रकन्ये इत्यस्य समास विग्रहं कुरु। पुत्रकन्ये पुत्र च कन्या च द्वंद्व समासः। लंबोदरः इत्यस्य समास विग्रहं कुरु। लंबोदरः, इसका समास विग्रह कीजिए। लंबम उदरम यस्य स गणेशः, बहुव्रीहि समासः। यथा कालम इत्यस्य समास विग्रहं कुरु। यथा कालम कालम अनतिक्रम्य अव्ययीभाव समासः। कालम अनतिक्रम्य। पदच्युतः इत्यस्य समास विग्रहं कुरु। पदच्युतः पदाच्युतः पंचमी तत्पुरुष समासः। त्रिभुवनम इत्यस्य समास विग्रहं कुरु। त्रिभुवनम त्रयाणां भुवनानां समाहारः, द्विगु समासः। जलदः इत्यस्य समास विग्रहं कुरु। जलदः जलम ददाति इति उपपद तत्पुरुष समासः। जलदः। तपोधनः इत्यस्य समास विग्रहं कुरु। तपः एव धनं यस्य स तपोधनः, बहुव्रीहि समासः। रोगमुक्तः इत्यस्य समास विग्रहं कुरु। रोगमुक्तः रोगात् मुक्तः, रोगमुक्तः पंचमी तत्पुरुष समासः। यथेच्छम इत्यस्य समास विग्रहं कुरु। यथेच्छम। इच्छाम अनतिक्रम्य अव्ययीभाव समासः। इच्छाम अनतिक्रम्य। ससखी इत्यस्य समास विग्रहं कुरु। ससखी। सख्याः सदृशः अव्ययीभाव समासः। सख्याः सदृशः ससखी। नगर सिद्धः इत्यस्य समास विग्रहं कुरु। नगर सिद्धः। नगरे सिद्धः सप्तमी तत्पुरुष समासः। नगरे सिद्धः, नगर सिद्धः। रक्तोत्पलम इत्यस्य समास विग्रहं कुरु। रक्तोत्पलम। रक्तम उत्पलम कर्मधारय समासः। तो ये थे समास के 101 उदाहरण। आशा है आपको पसंद आए होंगे। भाषा सरिता चैनल को सब्सक्राइब कीजिए, वीडियो को लाइक और शेयर जरूर कीजिए। कि हम तो दरिया हैं, हमें अपना हुनर मालूम है, जिस तरफ भी चल पड़ेंगे रास्ता बन जाएगा। बहुत बहुत धन्यवाद।